नमो भगवते वासुदेवाय। अथ अष्टादशोऽध्यायः। श्रीशुक उवाच। यतिर्ययातिः संयाति रायतिर्वियतिः कृतिः। षडिमेन हुषस्यासन्निन्द्रियाणि वदेहिनः। राज्यं नैच्छद् यतिः पित्रा दत्तं तत्परिणामवित्। यत्र प्रविष्टः पुरुष आत्मानं नावबुध्यते। पितरि भ्रंसिते स्थानादिन्द्राण्याधर्षणाद्विजैः। प्रापिते जगरत्वं वै ययातिरभवन् नृपः। चतस्रिष्वादिशद्दिक्षु भ्रातॄन् भ्राताय वीयसः। कृतदारो जुगोपोर्वीं काव्यस्य वृषपर्वणः। राजोवाच। ब्रह्मर्षिर्भगवान् काव्यः क्षत्रबन्धुश्च नाहुषः। राजन्यविप्रयोः कस्माद् विवाहः प्रतिलोमकः। श्रीशुक उवाच। एकदा दानवेन्द्रस्य शर्मिष्ठा नाम कन्यका। सखी सहस्रसंयुक्ता गुरुपुत्र्या च भामिनी। देवयान्या पुरोद्याने पुष्पितद्रुमसङ्कुले। व्यचरत्कलगीतालि नलिनी पुलिने बला। ता जलाशयमासाद्य कन्याः कमललोचनाः। तीरे न्यस्य दुकूलानि विजह्रुः सिञ्चतीर्मिथः। वीक्ष्य व्रजन्तं गिरिशं सहदेव्या वृषस्थितं। सहसोत्तीर्य वासांसि पर्यधुर्व्रीडिताः स्त्रियः। शर्मिष्ठा जानती वासो गुरुपुत्र्याः समव्ययत्। स्वीयं मत्वा प्रकुपिता देवयानीदमब्रवीत्। अहो निरीक्षतामस्या दास्याः कर्म ह्यसाम्प्रतम्। अस्मद्धार्यं धृतवती सुनीव हविरध्वरे। यैरिदं तपसा सृष्टं मुखं पुंसः परस्य ये। धार्यते यैरिह ज्योतिः शिवः पन्थाश्च दर्शितः। यान् वन्दन्त्युपतिष्ठन्ते लोकनाथाः सुरेश्वराः। भगवानपि विश्वात्मा पावनः श्रीनिकेतनः। वयं तत्रापि भृगवः शिष्योऽस्यानः पितासुरः। अस्मद्धार्यं धृतवती शूद्रो वेदमिवासति। एवं सपन्तीं शर्मिष्ठा गुरुपुत्रीमभाषत। रुषा स्वसन्त्युरङ्गीव धर्षिता दष्टदच्छदा। आत्मवृत्तमभिज्ञाय कथसे बहुभिक्षुकी। किं न प्रतीक्षसेऽस्माकं गृहान् बलिभुजो यथा। एवं विधैः सुपरुषैः क्षिप्त्वाचार्यसुतां सतीं। शर्मिष्ठा प्राक्षिपत्कूपे वास आदाय मन्युना। तस्यां गतायां स्वगृहं ययातिर्मृगयां चरन्। प्राप्तो यदृच्छया कूपे जलार्थी तां ददर्शः। दत्त्वा स्वमुत्तरं वासस्तस्यै राजा विवाससे। गृहीत्वा पाणिना पाणिमुज्जहारदयापरः। तं वीरमाहौ शनसी प्रेमनिर्भरया गिरा। राजन्स्त्वया गृहीतो मे पाणिः परपुरञ्जय। हस्तग्राहो परो मा भूद् गृहीतायास्त्वया हि मे। एष ईशकृतो वीर सम्बन्धो नौनपौरुषः। यदिदं कूपलग्नाय भवतो दर्शनं मम। न ब्राह्मणो मे भविता हस्तग्राहो महाभुज। कचस्य बार्हस्पत्यस्य शापाद्यमशपं पुरा।
ययातिरनभिप्रेतं दैवोपहृतमात्मनः मनस्तु तद्गतं बुद्ध्वा प्रतिजग्राह तद्वचः गते राजनिशा वीरे तत्र स्मरुदती पितुः न्यवेदयत्ततः सर्वमुक्तं शर्मिष्ठया कृतं दुर्मना भगवान् काव्यः पौरोहित्यं विगर्हयन् स्तुवन् वृत्तिं चकापोतीं दुहित्राशययौ पुरात् वृषपर्वातमाज्ञाय प्रत्यनीकविवक्षितं गुरुं प्रसादयन्मूर्ध्ना पादयोः पतितः पथि क्षणार्धमन्युर्भगवान् शिष्यं व्याचष्ट भार्गवः कामोऽस्याः क्रियतां राजन् नैनां त्यक्तुमिहोत्सहे तथेत्यवस्थिते प्राह देवयानी मनोगतं पित्रा दत्ता यतो यास्ये सानुगायातु मामनु स्वानां तत्सङ्कटं वीक्ष्य तदर्थस्य च गौरवं देवयानीं पर्यचरत् स्त्रीसहस्रेण दासवत् नाहुषाय सुतां दत्त्वा सहसर्मिष्ठयोऽसना तमाह राजन् शर्मिष्ठा माधास्तल्पेन कर्हिचित् विलोक्यौ सनसीं राजन् शर्मिष्ठा सप्रजां क्वचित् तमेव बभ्रे रहसि सख्याः पतिमृतौ सति राजपुत्र्यार्थितोपत्ये धर्मं चावेक्ष धर्मवित् स्मरन् शुक्रवचः काले दिष्टमेवाभ्यपद्यत यदुं चतुर्वसुं चैव देवयानी व्यजायत द्रुह्युं चानुं च पूरुं च शर्मिष्ठा वार्षपर्वणि गर्भसम्भवमासुर्या भर्तुर्विज्ञायमानिनी देवयानी पितुर्गेहं ययौ क्रोधविमूर्छिता प्रियामनुगतः कामी वचोभिरुपमन्त्रयन् न प्रसादयितुं शेके पादसंवाहनादिभिः शुक्रस्तमाह कुपितः स्त्रीकामानृतपूरुष त्वां जरा विशतां मन्द विरूपकरणी नृणां ययातिरुवाच अतृप्तोऽस्म्यद्य कामानां ब्रह्मन् दुहितरिष्मते व्यत्यस्यतां यथा कामं वयसा योऽभिधास्यति इति लब्धव्यवस्थानः पुत्रं ज्येष्ठमवोचत यदोतात प्रतीच्छे मां जरां देहि निजं वयः मातामहकृतां वत्स न तृप्तो विषयेष्वहं वयसा भवदीयेन रंसे कतिपयाः समाः यदुरुवाच नोत्सहे जरसा स्थातु मन्तरा प्राप्तया तव अविदित्वा सुखं ग्राम्यं वैतृष्ण्यं नैति पूरुषः तुर्वसुश्चोदितः पित्रा द्रुह्युश्चानुश्च भारत प्रत्याचक्षुरधर्मज्ञा ह्यनित्ये नित्यबुद्धयः अपृच्छत्तनयं पूरुं वयसोनं गुणाधिकं न त्वमग्रजवद्वत्स मां प्रत्याख्यातुमर्हसि पूरुरुवाच को नु लोके मनुष्येन्द्र पितुरात्मकृतः पुमान् प्रतिकर्तुं क्षमो यस्य प्रसादाद् विन्दते परम् उत्तमश्चिन्तितं कुर्यात् प्रोक्तकारी इति मध्यमः अधमो श्रद्धया कुर्यादकर्तोच्चरितं पितुः इति प्रमुदितः पूरुः प्रत्यगृह्णाज्जरां पितुः सोऽपि तद्वयसा कामान् यथावज्जुजुषे नृप सप्तद्वीपपतिः सम्यक् पितृवत् पालयन् प्रजाः यथोपजोषं विषयान्
जुजुषे व्याहतेन्द्रियः देवयान्यप्यनुदिनं मनोवाग्देहवस्तुभिः प्रेयसः परमां प्रीतिमुवाह प्रेयसीरः अयजद यज्ञपुरुषं क्रतुभिर्भूरि दक्षिणैः सर्वदेवमयं देवं सर्ववेदमयं हरिं यस्मिन्निदं विरचितं व्योम्नीव जलदावलिः नानेव भाति नाभाति स्वप्नमायामनोरथः तमेव हृदि विन्यस्य वासुदेवं गुहाशयं नारायणमणीयांसं निराशीरयजत्प्रभुम् एवं वर्षसहस्राणि मनः षष्ठैर्मनः सुखं विदधानोऽपि नातृप्यत् सार्वभौमः कदिन्द्रियैः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे 18 अध्यायः।